परिव्राजकाचार्यवर्या पदवाक्य प्रमाण पारावारपारेण यमनियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाध्यष्टांग योगानुष्ठान निष्ठा तपश्चक्रवर्ती अनाद्य विच्छिन्न श्री शंकराचार्य गुरु परंपरा प्राप्ता षड्दर्शन स्थापनाचार्या व्याख्यान सिंहासनाधीश्वरा सकल निगमागमसार हृदया सांख्यत्रय प्रतिपादका वैदिक मार्ग प्रवर्तका सर्वतंत्र स्वतंत्रा आदिराजधानी विद्यानगर महाराजधानी कर्णाटक सिंहासन प्रतिष्ठापनाचार्या श्रीमद्राजाधिराजगुरु भूमण्डलाचार्या ऋष्यशृङ्गपुरपराधीश्वरा तुङ्गभद्रातीरवासी श्रीमद्विद्याशङ्कर पादपद्माराधका श्रीमज्जगद्गुरु श्रीमदभिनव विद्यातीर्थ महास्वामि गुरुकरकमल सञ्जाता श्रीमज्जगद्गुरु श्री भारती तीर्थ महास्वामिना तत्करकमल सञ्जाता श्रीमज्जगद्गुरु श्री विधुशेखर भारती महास्वामिनां च चरणारविन्दयोः साष्टाङ्ग प्रणामान् समर्पयामः।